अथ 82तमः सर्गः। श्रुत्वा तु भीमनिर्ह्रादम् शक्राशनिसमस्वनम् वीक्ष्यमाणा दिशः सर्वा दुद्रुवुर्वानराभृशम् तानुवाच ततः सर्वान् हनूमान् मारुतात्मजः विषण्णवदनान् दीनाम् स्त्रस्तान् विद्रवतः पृथक् कस्माद्विषण्णवदना विद्रवध्वम् प्लवङ्गमाः त्यक्तयुद्धसमुत्साहाः शूरत्वम् क्वनुवो गतम् पृष्ठतोऽनुव्रजध्वम् मामग्रतो यान्तमाहवे शूरैरभिजनोपेतैरयुक्तम् हि निवर्तितुम् एवमुक्ताः सुसङ्क्रुद्धा वायुपुत्रेण धीमता शैलशृङ्गान्द्रुमांश्चैव जगृहुर्हृष्टमानसाः अभिपेतुश्च गर्जन्तो राक्षसान् वानरर्षभाः परिवार्य हनूमन्तमन्वयुश्च महाहवे सतैर्वानरमुख्यैस्तु हनूमान् सर्वतो वृतः हुताशन इवार्चिष्मानदहच्छत्रुवाहिनीम् स राक्षसानाम् कदनम् चकारसु महाकपिः वृतो वानरसैन्येन कालान्तकयमोपमः स तु शोकेन चाविष्टः कोपेन महता कपिः हनूमान् रावणिरथे महतीम् पातयच्छिलाम् तामापतन्तीम् दृष्ट्वैव रथः सारथिना तदा विधेयाश्वसमायुक्तो विदूरमपवाहितः तमिन्द्रजितमप्राप्य रथस्थम् सहसारथिम् विवेशधरणीम् भित्त्वा सा शिला व्यर्थमुद्यता पतितायाम् शिलायाम् तु व्यथिता रक्षसाम् च मूः निपतन्त्या च शिलया राक्षसामथिता भृशम् तमभ्यधावञ्छतशो नदन्तः काननौकसः ते द्रुमांश्च महाकाया गिरिशृङ्गाणि चोद्यताः क्षिपन्तीन्द्रजितम् सङ्ख्ये वानरा भीमविक्रमाः वृक्षशैलमहावर्षम् विसृजन्तः प्लवङ्गमाः शत्रूणाम् कदनम् चक्रुर्नेदुश्च विविधैः स्वनैः वानरैस्तैर्महाभीमैर्घोररूपा निशाचराः वीर्यादभिहता वृक्षैर्व्यचेष्टन्तरणक्षितौ ससैन्यमभिवीक्ष्याथ वानरार्दितमिन्द्रजित् प्रगृहीतायुधः क्रुद्धः परानभिमुखो ययौ सशरौघानवसृजन् स्वसैन्येनाभिसंवृतः जघानकपिशार्दूलान् सुबहून् दृढविक्रमः शूलैरशनिभिः खड्गैः पट्टिशैः शूलमुद्गरैः ते चाप्यनुचरांस्तस्य वानरा जघ्नुराहवे सुस्कन्धविटपैः शैलैः शिलाभिश्च महाबलः हनूमान् कदनम् चक्रे रक्षसाम् भीमकर्मणाम् सन्निवार्य परानीकमब्रवीत्तान्मनौकसः हनूमान् सन्निवर्तध्वम् ननः साध्यमिदम् बलम् त्यक्त्वा प्राणान् विचेष्टन्तो रामप्रियचिकीर्षवः यन्निमित्तम् हि युध्यामो हता सा जनकात्मजा इममर्थम् हि विज्ञाप्य रामम् सुग्रीवमेव च तौ यत्प्रतिविधास्येते तत्करिष्यामहे वयम् इत्युक्त्वा वानरश्रेष्ठो वारयन् सर्ववानरान् शनैः शनैरसन्त्रस्तः सबलः सन्न्यवर्तत ततः प्रेक्ष्य हनूमन्तम् व्रजन्तम् यत्र राघवः स होतु कामो दुष्टात्मा गतश्चैत्यम् निकुम्भिलामधिष्ठाय पावकम् जुहवेन्द्रजित् यज्ञभूम्याम् ततो गत्वा पावकस्तेन रक्षसा हूयमानः प्रजज्वाल होमशोणितभुक्तदा सार्चिः पिनद्धो ददृशे होमशोणिततर्पितः सन्ध्यागत इवादित्यः सुतीव्रोऽग्निः समुत्थितः अथेन्द्रजिद्राक्षसभूतये तु जुहावहव्यम् विधिना विधानवित् दृष्ट्वा व्यतिष्ठन्त च राक्षसास्ते महासमूहेषु नयानयज्ञाः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 82तमः सर्गः।